कर्मकाण्डम् अथ चतुर्दशोऽध्यायः। वेदोपदेशः। नामधारक उवाच। ज्ञानयोग इयानुक्तः सिद्ध्यै संन्याससत्पथः कुतो भगवता पश्चात् कर्मयोगः प्रकाशितः। अविद्याघातकं कर्म तदुत्थं कथमित्यमुं छिन्धि मे संशयग्रन्थिं भगवच्चरितासिना। सिद्ध उवाच। कर्कटीं तद्भवाघ्नन्ति यथा मृत्क्षालनं मृदा तथा विद्या च कर्मापि कर्मणैव विलीयते। साधनावधि तत्कार्यमुपात्तपरसाधनः ततः सन्न्यस्य शमवान् भवेन्नैष्कर्म्यसिद्धिभाक्। प्रकृत्युत्थगुणैः कोऽपि जात्वकर्मा न तत्फले सक्तो ज्ञोऽसक्त इद्विद्वानस्येदं लोकसङ्ग्रहे। अहं यथानुतिष्ठामि लोकस्तदनुगो भवेत् नेदं साध्विति मत्वा जः कर्मयोगं जगौ प्रभुः। कर्मयोगमयं तस्य चेष्टितं शृणु सादरं यच्छ्रुत्वा भवसम्बन्धं छित्त्वा याति परं पदं। ब्रह्मधृग्यवनो राजा कश्चिद्धिंस्रो भवत्खलः सदस्याहूय विप्रान् सस्वाग्रे वेदानपाठयत्। वेदान् पठन्ति ये सार्थास्तेभ्यो दास्ये धनं बहु इत्याकर्ण्य तदुक्तं ये रैलुब्धास्ते तथा भजन्। श्रुत्वा खलोऽपि वेदार्थं द्विजाग्रे ब्राह्मणान् श्रुतिः अकुत्सयद्गवाशेन मिथ्याचारो मतोऽखिलः। एवं सत्येकदा विप्रौ वैदिकावेत्य दुर्विधौ मत्तौ तमूचतु राजन् वेदशास्त्रविदौ स्व इत। अस्मत्तुल्यौ न कौ क्वापि त्वन्निघ्नाश्चेदिहानय। श्रुत्वेदं स्वाश्रितेभ्योराट् शशंसोचुः खलं हिते। न यान्ति सम्मुखे केऽपि तयोस्तत्तौ समर्चय। राजाप्यानर्चतौ विप्रौ गजावारोह्यभूषितौ। जैह्योपस्थ्यसुखासक्तिनिदानेनेदृशी स्थितिः वेदज्ञानामधः पातशङ्कावर्जितचेतसाम्। विप्रावूचतुः। विद्यापरिश्रमो वादं विना न सफलोऽस्ति नौ तदा ज्ञापय गच्छावो गां जेतुं विदुषो द्विजान्। स तथाप्यादिशद्विप्रपराभवपरो नृपः जयपत्रं द्विजान् जित्वा गृह्णन्तौ चेरतुर्भुवम्। वावदूकतया मिथ्या द्विजांस्तर्जयतोः सदा विवादं त्याजितैः प्राज्ञैर्जयो भूद्विशदस्तयोः। त्रिविक्रमं त्रयीज्ञं तौ श्रुत्वा गत्योचतुः कुरु चेद्वेदज्ञोऽसि वादं नौ देहि वाजयपत्रमित्। त्रिविक्रम उवाच। वेदज्ञास्त्वादृशाः पूज्या द्विजौ नाहं तथाविधः
यतौ जयाजयसमे जिते किं वां भवेदिह। पश्येमान्यमितानि त्वं पत्रं देहीति भाषितः। ताभ्यां दास्ये गुरोरग्र इत्युक्त्वा श्रीगुरुं ययौ। तौ मत्तौ श्वासनारूढौ मूढौ तमनुजग्मतुः। मठे श्रीगुरुमासाद्य तमस्तौषीत् त्रिविक्रमः। नम ओङ्काररूपाय निर्गुणाय गुणात्मने जगद्गुरो परानन्दमूर्ते जय जयाच्युत। नाज्ञानान्धः परं वेत्ति यं घूक इव भास्करं सत्वं भो मत्तविप्रद्विड्द्विजौ शासितुमर्हसि। स्तुत्वैवमादितः सर्वं शशंसागमकारणं तौ प्राह गुरुरप्याप्तौ साध्यमेतेन किं द्विजौ। विप्रावूचतुः राज्ञा ज्ञप्तौ द्विजान् जेतुमावां विद्वत्तमौ भुवि। अत्रानीतावनेनोभौ भिक्षु किं वेद पारगौ। श्रीगुरुरुवाच गर्वेणैव प्रणष्टा स्युराक्षसा असुरा द्विजौ। अनादीन् कृत्स्नशोऽनन्तान् कोऽपि वेदान्न वेदरे। ब्रह्मचर्याश्रमे वेदान् पठितुं प्राक् तपोतपत्। भरद्वाजो विधिः प्रीतस्तस्मै वेदानदर्शयत्। दृष्ट्वा भास्वद्वेदराशीन् शङ्कितो भूदृशिर्ददौ। त्रीन्मुष्टीन् ऋषयेद्यापि पठ्यमानो न पारगः। पैलो वैशम्पायनश्च जैमिनिश्च सुमन्तुकः। ऋग्यजुस्सामाथर्वाख्या अशिक्षन्तः श्रुतिः क्रमात्। गुरुर्व्यासो हरिः साक्षात् ततोऽत्र प्रसृता श्रुतिः। पठिता कतिचिद्वेदा आयुष्मद्भिर्युगान्तरे। शाखयैवाल्पायुषोऽत्र मन्दा वेदज्ञमानिनः। प्रतिग्रहपरान्न स्त्रीसक्ताः सिद्धिविवर्जिताः। व्यासेनोक्ताश्चतुर्वेदाः शाखाङ्गोपाङ्गसंयुताः। आयुर्वेदस्ततो ऋग्वेदस्योपवेद उत। स्वर्णोत्तरीगोत्रजो गायत्रच्छन्दो ब्राह्मदैवतः। द्व्यरत्निमात्रो दीर्घाक्षऋग्वेदो व्यक्तकन्धरः। शाकला बाष्कला तस्याः साङ्ख्यायन्याश्वलायनी। माण्डूक्येत्थं पञ्चशाखा अष्टौ विकृतयस्त्वृचः। निरुक्तं व्याकृतिर्ज्योतिश्छन्दः शिक्षा च कल्पकः। अस्येमानि षडङ्गानि वेत्तीमं कोऽद्य कृत्स्नशः। पञ्चारत्निमितोऽर्काभः कपाली कृशदीर्घकः। यजुर्वेदो धनुर्वेदः क्षत्रेष्टोऽस्योपवेद उत। त्रिष्टुप्छन्दो भरद्वाजगोत्रजो विष्णुदैवतः। षडशीतिभिदोऽङ्गानि प्राग्वदष्टादशास्यतु। परिशिष्टान्युपाङ्गानि षडे वैष इयान्ततः।
क्षमीदान्तःशुचिस्रग्वी चर्मी दण्डी तृतीयकः षडरत्निमितोऽस्योपवेदो गान्धर्वसंज्ञकः रुद्राधिदेवो जगति छन्दः काश्यपगोत्रजः हता नष्टाश्चापि शिष्टा नवाष्टौ च भिदोऽस्यतु सामाङ्गोपाङ्गभेदेन कः पुमान् वेदितुं क्षमः चण्डस्तीक्ष्णोऽसितः कामरूपी क्षुद्रक्रियोऽशुभः स्वदारातुष्टोऽथर्वाख्यः शस्त्रास्त्रोपाङ्गवेद उत वैजानगोत्रजोऽनुष्टुप्छन्दा एषैन्द्रदैवतः नवास्य भेदाः सम्पूर्णाः कल्पाः पञ्चात्र वेत्तिकः वर्षेद्य भारते कर्मभ्रष्टा हीना द्विजातयः वेदान् क्रीणन्त्यन्त्यजाग्रे सत्त्वहीना अतोऽभवन् उत्सृष्टोपाकृताभ्यस्तगुप्तवेदमनुर्भुवि किं न दास्यति विप्रेभ्यः प्रत्येकः कामधेनुवत् देवाधीनं जगन्मन्त्रनिघ्ना देवास्तु मन्त्रकाः ब्रह्माधीना ब्राह्मणा मे देवता विष्णुरब्रवीत् सर्वस्वदक्षिणा भूपैर्दत्तापि ब्राह्मणैः पुरा नात्ता कृतोद्रिस्तृणवत् सुसत्त्वाच्चाद्रिवत् तृणम् वशसर्वामरास्तेऽपि तदा स्वल्पज्ञमानिनः युवां भ्रष्टौ भ्रष्टमन्त्रौ स्वल्पज्ञौ प्राज्ञमानिनौ आत्मस्तुतिपरौ ब्रह्मद्विषौ साध्वात्मवञ्चकौ त्वत्तुल्या ये पुरा जातास्ते ब्रह्मराक्षसाः विप्रावोचतुः नैतावच्छ्रोतुमाप्तौ स्वो विवादं कुरु चेन्न वां तच्छक्तिर्जयपत्रं नौ युवाभ्यां दीयतामिति तथेत्युक्त्वोद्वीक्ष्य यान्तमानयित्वान्त्यजं प्रभुः लेखा उल्लिख्य सप्ताभ्युत्क्रामयन्तमवाचयत् प्राचीनसप्तजन्मज्ञो रेखास्पर्शनतोऽभवत् आद्यां गत्वास्मि बुरुडो मातङ्ग इति भाषितम् द्वितीयान्तु किरातोत्थो रावण्याख्य इतीरितं तृतीयाञ्च नदीतीरस्थो गाङ्गेय इतीरितम् चतुर्थीं वै कृषिपटुः शूद्रोऽस्मीत्यभिभाषितं पञ्चमीं सोमदत्ताख्यो वैश्योऽस्मीत्युदितं ततः षष्ठीं गोवर्धनाख्योऽहं क्षत्रशूर इतीरितं सप्तमीं वेदशास्त्रज्ञो ब्राह्मणोऽस्मीति भाषितम् तदास्य मन्त्रितं भस्म क्षिप्त्वाङ्गे प्रभुराहतं चेद्वेदज्ञोऽसि विप्रौद्राग्विवादेन पराजहि इति श्रुत्वेष वाक्यं तौ प्रत्याहतधियौ भिया कम्पितौ श्रीगुरुं गत्वा विप्रौ शरणमूचतुः ब्रह्मद्विषौ स्वः पापिष्ठौ दुष्टसङ्गाहितभ्रमौ
मूढौ नौ दुर्गतिं यान्तौ समुद्धर्तुं हरेर्हसि। श्रीगुरुरुवाच म्लेच्छाग्रे पठिता वेदा धिक्कृता ब्राह्मणा यतिः तत्कर्म परिपाकार्थं राक्षसौद्राग्भविष्यथः। सन्तप्तत्वाद्वादशाब्दानुषित्वा शान्तरूपतः पठ्यमानानुवाकोपदेशाद्विप्राय वां गतिः। इत्युक्तौ गुरुणा गत्वा भीमां स्नात्वा मृतावुभौ राक्षसौ गुरुवाक्यात्तौ भूत्वा तत्रैव तस्थतुः। तत्रयान् द्वादशाब्दान्ते द्विजो विस्मृतवान् मनुम्। तस्मै शशंततुस्तं तौ तदा मुक्तौ स्वरीयतुः। स्वधर्ममुत्सृज्य मदेन ये द्विजान् गुरून् द्विषन्तः खलु राक्षसा वने। भवन्ति पापोऽपि यदानुतापितः कनिष्ठशिक्षो भवति द्विजाविव। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते कर्मयोगे वेदोपदेशो नाम चतुर्दशः। अवधूतचिन्तन श्रीगुरुदेवदत्त।